प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य। ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंदः नन्दा शक्तिः रक्तदंडिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरित्र पाठे विनियोगः। खड्गम् चक्रगदे सुचाप परिहां चोलं भसुंदीं शिरा शंखं संनदतीं दरैस्त्रिनयनां सर्वांगभूषाभिदां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामां स्तौसपि देहरो कमलजो हन्तुं मधुकैटभम्। ओम नमश्चण्डिकायै ओम ऐं मार्कण्डेयोवाचो सवर्णी सूर्यतनयो यो मनो कथ्यतेष्टमः निशामय तदुत्पत्तिर्विस्तराद्गदतो मम महामायानुभावेन यथा मनवन्तराधिपः सबभूव महाभागः सावर्णिस्तनयोरवे श्वारोजुषेन्दरे पूर्वं चैत्र्यवंशोऽशमोद्भवा सरुतो नाम राजा भूसमस्ते क्षितिमण्डले तस्य पाद्यतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूव शत्रुवो भूपाः कोलाद्विदभंसिनस्तदा तस्य तैर्भवद्युद्धमति प्रबलदण्डिनः न्यूनैरपि स ते युद्धे कोलाविदभंसिविर्जितः ततः सपुरमायालो निजदेशाधिपो भवत् आक्रान्तः स महाभागस्तैः सदा प्रबलारिभिः अमात्यरिहरिभिर्दुष्टैः दुर्बलश्च दुरात्मभिः कोशो बलं चाहृतं तत्रापि सपुरे तदा ततो मृगया व्याजेन हतस्वाम्या स भूपतिः एकाकी हयमारुह्या जगाम गहनं वनं स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसा प्रशान्तस्वापराकीर्णं मुनिशिष्योपशोभितम् तत्सोपं चित्रकालं च मुनिनाथेन सत्कृता इतश्चेतश्चपि चरणस्तस्मिन् मुनिराश्रमे सोचिन्तयत् तदा तत्र ममध्वा कृष्णचेतना मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हित मद्वृत्तिस्ते रषद्वृत्तिर्धर्मदा पालकेन वा न जाने स प्रधानो मे शूरस्ति सदा मद मम वैरिव संज्ञातः कानुभोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजने अनुवृत्तं ध्रुवं तेभ्यः कुर्वन्त्यन्यमहीनृताम् अशम्यक् वैशीलस्तैः कुर्वन्ति सततं व्ययम् सञ्चिता सोऽपि दुःखेन क्षयं कोऽसौ गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिव तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सा सपृष्टस्तेन कस्त्वं भो हेतुश्चागमने तृकः शशौ कवि कस्मात्त्वं धनुमनानैव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सतं वैश्या प्रश्रयावनतो नृपम् वेश्य उवाच समादीर्णामपेश्योहामुत्पन्नो धनिनां कुले पुत्रदाने निरस्तस्य धनलोभादि साधुभिः विहीनस्य धनैर्दारैः पुत्रैरादाय मे धनम् वनमव्यागतो दुःखे निरस्तश्चाप्तबन्धुवि सोऽहं न वेद पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं सुजनानां च उदाराणां चात्र संस्थिता किं न तेषां गृहे क्षेममक्षेमं किं न साम्प्रतं कथं ते किं न सप्रत्ता दुर्वित्ताः किं न मे सुताः। राजोवाच ये निरस्तोऽथमालुब्धैः पुत्रदारादिभिर्धनैः ते सुखिं भवतः स्नेहामनुवदनादिमानसम् वेश उवाच एवमेत यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये सन्त्यज्य पितृस्नेहं धननुवदैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मना किमेतन्नापि जानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेषु विबन्धुषु
तेषां कृते मनिस्वासौ दौर्मनस्यं च जायते करोमि किं येन मनस्ते सप्रीति सुनिष्ठुरम्। मार्कण्डे उवाच ततस्तौ संहितौ विप्रतौ मुनिं समुपस्थितौ समाधर्नाम कैश्योऽसौ स च पार्थिव सत्तमा कृत्वा तूतो यथा न्यायं यथार्हतेन संविदम् उपविष्टौ कथा काश्चिच्चक्रुदुर्वेश पार्थिवौ राजोवाच भगवस्त्वामहं प्रश्नोमिच्छामेकं वदस्व तत् दुःखायाय न मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राजाज्ञे सुखिलेष्वपि जानतो प्रियताज्ञस्य किमेतन्मुनिसत्तमा अयं च हनकृतः पुत्र यदारे भृत्तेस्तथोज्जिल स्वजनेन च सन्तप्तस्तेषु हार्दे तथाप्यति एवमेष तदाहं च द्वामुप्यति यत् दुःखितौ दृष्टतोऽसेति विषये मम त्वा कृष्णमानसो तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिर्वाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग यापि चैवं पृथक्कृत दिवान्दाः प्राणिनः केचित् रात्रावन्दास्तथा परे केचित् वा तथा रात्रौ प्राणिनस्तुल्यदृष्टया ज्ञानिनो मनुजाः सत्यं किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादय ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यो तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गान् छाओ चक्षुषु तन्मोक्षाकृतान् मोहात् पीड्यमानान् भिक्षुना मानसा मनुजा व्याघासा विलासाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतां किं न पश्यसि तथापि मम तावर्ते मोहगर्ते निपालिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्रा विस्मयाकारो योगनेत्र जगत्पते महामाया हरश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवतीश बलादागृह्य मोहाय महामाया प्रयक्षते तया विसृज्यते विश्वं जगत्ते तच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्ते हेतुभूता सनातनी संसारबन्धहेतुश्च सेव सर्वेश्वरेश्वरी राजोवाच भगवन् कायि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मा साशिकेन्द्रजा यत्प्रभावा च सा देवी यत्स्वरूपा यदनुभवा तत् सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बर। ऋषिर्वाच नित्येव सा जगन्मूर्तिस्तरया सतया सर्वमिदं ततं तथापि तत्समुत्पत्ते बहुधा श्रूयतां मम देवानां कार्यसिद्धिर्कामाभिर्भवति सा यदा उत्पन्नेत् तदा लोके सा नित्याभिधीयते योगे निद्राविदा विष्णो जगत्ये कारणवीकृते आस्तीरसे समुवचत् कल्पान्ते भगवान् प्रभो तदा द्वा वसुनो घोरो विकियातो मधुकैटभो विष्णो कर्णमनोद्भूतो हन्तुं ब्रह्माणमुद्यतो सनाभि कमले विष्णो स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरो शुक्रो प्रसुप्तं च जनार्दनम् तुष्टाव योगि निद्रां तामेकाग्रतय स्थिता त्रिबोधनाथाय हरिर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थिरसंहारकारिणीं निद्रां भगवतीं विष्णुमतुलां तेजस प्रभो। ब्रह्मोवाच तं स्वाहा तं सदा तं हि वषट्कारः षडात्मिका सदा तं मक्षरे नित्ये तदा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानोच्चार्य विशेषता त्वमेव सन्ध्या सावित्री तव देवी जननी पदा त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाद्यते देवे त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितरूपा च पालिने तथा संवृतरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी
त्रिकंडेश्वरं जसर्वश्य गुणत्रयविभाविनी कालरात्रिर्वारात्रिर्मोहरात्रिश्चतारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि सदा तुष्टि समसांते क्षांतिरेव च खड्गिनी शूलिनी घोरा गगनी चक्रिणी तथा शंखिनी चापिनी बाणाभुषुण्डी परिकायुधा सौम्या सौम्यता शेष सौम्येभिस्पति सुन्दरी परा पराणा परमतमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सद् सद् वाक्यदात्मिके तस्य सर्वस्य यः शक्ति सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यतियो जगत् सोऽपि निद्रावसं नीतः कस्त्वां स्तोतुमहेश्वरः विष्णुः शरीरग्रहण महमेशान एव च कारितास्ते यतो तस्त्वं कायस्तोतुं शक्तिमान् भवेत् सा तु मिथ्या।